राविर्व्यतसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासाशिगौर्यौ मुखमपि तमनो यस्य वास्तेयमप्तिः अन्तस्तं यस्य विश्वं सुरनरगगो भोगि गन्धर्वदैत्यै कुलो नवात्मा व्यहरद्देव पदेषु देवहूत्या शतवर्षमदव्यतीतशोऽयं नवकन्या समवाप्य धन्यरूपाः मलयाळसमुद्यतोऽपि गान्ताहितकृत्वा अग्रे पश्यामि तेजो निबिडतरकलायावली लोभनीयम् पीयूषप्लवितोऽहम् तदनु तदुदरे दिव्यकैशोरवेशम् तारुण्यारम्भरम्यम् परमसुखरसास्वादरोमाञ्चिताङ्गैः आवीतम् नारदाद्यैः विलसदुपनिषत् सुन्दरी मण्डलैश्च नीलाभम् कुञ्चिताग्रम् घनममलतरम् संयतम् चारुभङ्ग्या रत्नोत्तम् साभिरामम् वलयितमुदयच्चन्द्रकैः पिञ्छजालैः मन्दारस्रन्निवीतम् तव पृथुकबरी भारमालोकयेऽहम् स्निग्धश्वेतोर्ध्वपुण्ड्रामपि च